श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं सप्तनवतितमः सर्गः। हन्यमाने बले तूर्णं मन्योन्यं ते महामृगे सरसीव महाघर्मे सुपक्षीणे बभूवतुः स्वबलस्य तु गातेन विरूपाक्ष वधेन च बभूव द्विगुणं क्रुद्धो रावणो राक्षसाधिपः प्रक्षीणं स्वबलं दृष्ट्वा वध्यमानं वलीमुखैः बभूवास्य व्यथा युद्धे दृष्ट्वा दैवविपर्ययम् उवाच च समीपस्थं महोदरमनन्तरम् अस्मिन् काले महाबाहो जयाशा त्वयि मे स्थिता जहि शत्रु चमूं वीर दर्शयाद्य पराक्रमं भर्तृपिण्डस्य कालोऽयं निर्वेष्टुं साधु युध्यताम् एवमुक्तस्ततेत्युक्त्वा राक्षसेन्द्रो महोदर प्रविवेशारिसेनां स पतङ्गैव पावकम् ततः स कदनं चक्रे वानराणां महाबलः भर्तृवाक्येन तेजस्वी स्वेन वीर्येण चोदितः वानराश्च महासत्त्वाः प्रगृह्य विपुलाशिलाः प्रविश्यारिबलं भीमं जज्ञुस्ते सर्वराक्षसान् महोदरस सुसंक्रुद्धः शरैः काञ्चन भूषणैः चिच्छेदपाणिपादे पादोरु वानराणां महाहवे ततस्ते वानराः सर्वे राक्षसानां महामृदे दिशो दशद्रुताः केचित् सुग्रीवमाश्रिताः प्रपग्नं समरे दृष्ट्वा वानराणां महाबलम् अभिदुद्राव सुग्रीवो महोदरमनन्तरं प्रगृह्य विपुलां घोरां महीधरसमां शिलां चिक्षेप च महातेजस् तद्वदाय हरीश्वरः तामा पतन्तीं सहसा शिलां दृष्ट्वा महोदर असम्भ्रान्तस्ततो बाणैर्निर्बिभेत ततः शिलां राक्षसा तेन बाणौगैर्निकृता सा सहस्रदा निपपात तदा भूमौ गृध्रचक्रमिवाकुलं तां तु भिन्नां शिलां दृष्ट्वा सुग्रीवः क्रोधमूर्छितः सालमुत्पाट्य चिक्षेप तं स चिच्छेदनैकदा शरैश्च विदधारैणं शूरपरबलार्दन सददर्श ततः क्रुद्धः परिघं पतितं भुवि आविद्यतु सतं दीप्तं परिघं तस्य दर्शयन् परिगेणोग्रवेगेण जघानास्य हयोत्तमान् तस्माद्धतहयाद्वीरः सोऽवप्लुत्य महारथात् गदां जग्राह संक्रुद्धो राक्षसोत महोदरः गदा परिगहस्तौ तौ युधिवीरौ समीयतुः नर्दन्तौ गोष्ठशप्रक्यौ गणान्विव सविद्युतौ ततः क्रुद्धो गदां तस्य क्षेपरजनीचरः ज्वलन्तीं भास्कराभासां सुग्रीवाय महोदरः गदां तां सुमहाघोराम् आपतन्तीं महाबलः सुग्रीवो रोषमाभ्राक्षः समुद्यम्य महाहवे आजगान गदां तस्य परिघेण हरीश्वरः पपात तरसा भिन्नः परिघस्तस्य भूतले ततो जग्राह तेजस्वी सुग्रीवो वसुधातलात् आयसं सुमलं घोरं सर्वतो हेमभूषितं सतमुद्यम्य विचिक्षेप सोऽप्यस्य प्राक्षिपद्गतां भिन्नान् वन्योन्
यमासाद्य पेततुस्तौ महीतले ततो भिन्नप्रहरणौ मुष्टिभ्यां तौ समीयतुः तेजो बलसमाविष्टौ दीप्ताविव हुताशनौ जग्नुतुस्तौ तदान्योन्यं नदन्तौ च पुनः पुनः तलैश्चान्योन्यपमासाद्य पेततुश्च महीतले उत्पेततुस्तदा तूर्णं जग्नतुश्च परस्परं भुजैश्चक्षिपत् वीरा वन्योन्य मपराजितौ जग्मतुस्तौ श्रमं वीरौ बाहुयुद्धे परन्तपौ जगारच तथा तदा खड्गम् अदूरपरिवर्तिनं राक्षसश्चर्मणा सार्धं महावेगो महोदर तथैव च महाखड्गं चर्मणा पतितं सः जग्राह वानरश्रेष्ठः सुग्रीवो वेगवत्तरः ततो रोषपरीताङ्गौ नदन्तावभ्यधावताम् उद्यतासीरणे हृष्टौ युद्धे शस्त्रविशारदौ दक्षिणं मण्डलं चोभौ सुतूर्णं संपरियतुः अन्योन्यमभिसंक्रुद्धौ जये प्रणिहितावुभौ सतुशूरो महावेगो वीर्यश्लाघी महोदरः महावर्मणि तं खड्गं पातयामास दुर्मतिः लग्नमुत्कर्षतः खड्गं खड्गेण कपिकुञ्जरः जहारस शिरस्त्राणं कुण्डलोपगतं शिरः निकृत्तशिरसस्तस्य पतितस्य महीतले तद्बलं राक्षसेन्द्रस्य दृष्ट्वा तत्र न दृश्यते हत्वां तं वानरैः सार्धं ननादमुदितो हरिः चुक्रोध च दशग्रीवो बभौ हृष्टश्च राघव निषन्न वदनाः सर्वे राक्षसादीन चेतसः विद्रवन्ति ततः सर्वे भयवित्रस्तचेतसः महोदरं तं विनिपात्य भूमौ महागिरे कीर्णमिवैकदेशं सूर्यात्मजस्तत्र राजलक्ष्म्या सूर्यस्वतेजोभिरिवा प्रदृश्यः अत विजयामवाप्य वानरेन्द्रः समरमुखे सुरसिद्धयक्ष सङ्गैः अवनितलगतैश्च भूतसङ्गैः हर्ष समाकुलितैर्निरीक्षमाणः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 97वां सर्गः।